नारायणीयं दशकं 84 क्वचिदतः तपनोपरागकाले पुरिनिदधत्कृतवर्मकामसूनु यदुकुलमहिलावृतः सुतीर्थं समुपगतोऽसि समन्तपञ्चकाख्यम् बहुतरजनताहिताय तत्र त्वमपि पुनन्विनिमज्यतीर्दतोऽयं द्विजगणपरिमुक्तवित्तराशिः तममिलथा कुरु पाण्डवादिमित्रैः तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदित भवदा हृतिप्रकारैः अतिमुमुदे सममन्य भामिनीभिः तदनु च भगवन्निरीक्ष्य गोपा नतिकुतुकादुपगम्य मानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधूसरसं त्वमन्वयासीः सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदां नितम्बिनीनाम् अतिरसपरिमुक्तकंसुलीके परिचयहृद्यतरे कुचेऽन्यलैषीः रिपुजनकलहै पुनः पुनर्मे समुपगतैर्यती विलम्बनाभूत् इति कृतपरिरम्भणे त्वयि द्राक् अतिविवसा खलु राधिका निलील्ये अपगतविरहव्यतास्तदाता रहसि विदाय ददात तत्त्वबोधं परमसुखचिदात्मकोऽहमात्मेति उदयतु वः स्फुटमेव चेतसीति सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवदमुतः परं तु तासां परमसुखैक्यमयी भवद्विचिन्ता मुनिवरनिवहैस्तवाथ पित्रा दुरितशमाय शुभानि प्रोच्यमानैः त्वयि सति किमिदं शुभान्तरैः ऋत्युरुहसितैरपि याजितस्तदासौ सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदुजनमहितासिमासमात्रं भवदनुषङ्गरसम्पुरेव बेजुः व्यपगमसमये समेत्य राधां दृढमुपगुह्य निरीक्ष्य वीतखेदां प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि मां गदेभ्यः नारायण अखिलगुरो भगवन्नमस्ते।